इति गुह्यतमं शास्त्रम् इदमुक्त मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति गुह्यतमम् इति ह्रस्वाक्षमुलु गुह्यतमं ह कल्पि गु यतमं गुह्यतमं शास्त्रं शास्त्रं शास्त्रम् इति गुह्यतमं शास्त्रम् इदमुक्तम् इदमुक्तं मया नघ मया नघ इदमुक्तं मया नघ एतद् बुद्ध्वा एकलव्यलो पलिके ए एतद् बुद्ध्वा एतद् बुद्ध्वा एतद् बुद्ध्वा बुद्धिमान् स्यात् बुद्धि दाकि महाप्राणाक्षमु धावत्तु बुद्धि स्यात् బుద్ధిమాన్ స్యాత్ చివరిలో పల్లుత ఏతద్ బుద్ధ్వ బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ కృతకృత్యశ్చ అని చాకి చావత్తు పలకకూడదు ఇక్కడ తాళవ్య చాకి చావత్తు కృతకృత్యశ్చ కృతకృత్యశ్చ భారత चिदरिलोकालोकम् इति गुह्यतमं शास्त्रम् इदमुक्तं मया बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत